श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां निवृत्तनार्याः स्वरूपं किं शक्ततावच्छेदकं किम् इति विचारः कृतः। अत्र व्याख्यानं मूलस्य व्याख्यानम् इदानीं पश्यामः। प्रकृतमनुसरति अत इति। अत्र नैयायिकानां मतं मध्ये खण्डनं, नैयायिकमतस्य खण्डनं पूर्वं क्रियमाणमासीत्। सः विचारः समाप्तः इति कृत्वा इदानीं निषेधस्य निवर्तनायाः स्वरूपं चिन्त्यते। अतः नै असमभिव्याहारस्थले इत्येवं बलवदनिष्ठ अननुबन्धित्वं लिङ्गर्थः तदभावः नयाद्योत्यते। अनिष्टसाधनत्वे लिङ्गाः लक्षण नैपदं तात्पर्यग्राहकम् अथवा इष्टोत्पत्ति नान्तरीयकदुःखादिकदुःख अजनकत्वम् इत्यादि नैयायिकोक्तानामर्थानाम् अयुक्तत्वादित्यर्थः। अतः इत्यस्य नैयायिकोक्तस्य पक्षस्य अत्यन्तमयुक्तत्वादित्यर्थः। के पक्षाः बलवदनिष्ठ अननुबन्धित्वं लिङ्गर्थः तदभावः नयाद्योत्यते। आदौ उक्तः पक्षः अनिष्टसाधनत्वे लिङ्गः लक्षण नैपदं तात्पर्यग्राहकं नवीनतार्किकाणाम् अभिप्रायः। इष्टोत्पत्तिनान्तरीयकदुःखादिकदुःख अजनकत्वम् इत्यादि इदञ्च एतेन परास्तमित्यत्र मध्ये उक्तः पक्षः। एते सर्वेपि पक्षाः युक्ताः वर्तन्ते। अतः इति नै असमभिव्याहारे एवं सोमेन यजेत इत्यादौ नै असमभिव्याहारे यथा प्रवर्तनात्वं स्वीक्रियते, प्रवर्तना स्वीक्रियते, तद्वत् नै समभिव्याहारस्थले नकलञ्जं भक्षेदित्यादौ निवर्तनापि स्वीकार्या इत्यर्थः। तत्र लोकव्यवहारं प्रमाणयति। निवर्तनायाः सद्भावे किं प्रमाणं? लोकव्यवहारः एव प्रमाणम् इति आचार्योपदेशादिति। आचार्योपदेशात् निवृत्तः न स्वतः न वा अन्योपदेशादित्येवं तस्याः पंक्तेः एव। निवर्तना प्रवृत्त्यभावरूपा एव नातिरिक्तः पदार्थः इति स्वसिद्धान्तस्य समनन्तरमेव वक्ष्यमाणत्वादाः प्राचां मते इति। प्राचां मते एवं निवृत्ति प्रवर्तनात्वदेव निवृत्तिजनकव्यापारत्वादिरूपम् इत्येवम्। वस्तुतः निवर्तना प्रवृत्त्यभावरूप इति नास्ति। यद्यपि एवम् एतैः लिखितं निवर्तना प्रवृत्त्यभावरूप इति, परन्तु अग्रे स्वयं वयं द्रष्टुं प्रभवामः प्रवृत्त्यभावनिवृत्त्योर्वा न भेदः। प्रवृत्त्यभावः एव निवृत्तिः। निवर्तना अन्य, निवृत्तिरन्य। प्रवृत्त्यभावनिवृत्त्योः अभेदः। निवृत्तिर्नामक प्रवृत्त्यभावः। निवृत्तेः प्रयोजकः धर्मः निवर्तनम् इत्येव। अन्यथा तत्र अन्यथा यः सम्बन्धः अत्र अस्माभिः निरूप्यते स्वविषयकज्ञानविशेषजन्य अनुमितिप्रयोज्य अभावप्रतियोगित्वसंसर्गः इति यदुच्यते स्वं निवर्तन, निवर्तनाविषयकज्ञानविशेषजन्य अनुमितिः नाम प्रवृत्त्यभावविषयकानुमितिरिति वा, तथा न भवति। अतः तत्प्रयोज्यः अभावः प्रवृत्त्यभावः। प्रवृत्त्यभावः अन्यः, स्वपदग्राह्यनिवर्तन अन्य। लिङ्गर्थः निवर्तन, लिङ्गर्थस्य स्वविषयकमित्यस्ति। लिङ्गर्थो नाम निवर्तन, निवर्तना स्वविषयकज्ञानविशेषमित्यत्र स्वशब्देन निवर्तना स्वीक्रियते चेत् प्रयोज्य अभावो नाम कः तर्हि? तत्र प्रवृत्त्यभावः एव अपेक्षते। अभावप्रतियोगित्वसंसर्गेण कृतो अन्वेति चेत् अभावप्रतियोगी कृतिश्चेत् प्रतियोगिनी कृतिश्चेत् तादृश अभावः प्रवृत्त्यभावः भवति। तर्हि प्रवृत्त्यभावः पुनः अत्र स्वपदेन अत्र प्रवृत्त्यभावे एव स्वीकृतः, पुनः अत्रापि प्रवृत्त्यभाव इत्यादि न घटते। अतः इदं मतं वस्तुतः सम्यक् नास्ति। ग्रन्थकारस्यापि एवं नेष्टं। स्वयं तत्र प्रवृत्त्यभावनिवृत्त्योः अभेदं वदति, तावतापि प्रवृत्त्यभावनिवर्तनयोः भेदस्तु इष्यते एव इत्येवम्। सः निवर्तना रूपा एव इति नास्ति वस्तुतः। न अतिरिक्तः पदार्थः निवर्तनात् अतिरिक्तः पदार्थः इष्यते इति स्वसिद्धान्तस्य समनन्तरमेव वक्ष्यमाणत्वादः प्राचाम्यते इति। प्राचाम्यते इत्यस्य अवतरणिका वक्तव्या। अतः एवम् उक्तं। वस्तुतः प्राचाम्यते इत्यस्य अवतरणिका कथं वक्तव्या इति चेत् निवृत्तिः प्रवृत्तिः अनयोर्भेदः अस्ति। अतः निवृत्तिजनकव्यापारत्वम् इत्येव उच्यताम् नैयायिकमताद्यनुरोधेन। प्राचाम्यते तथा अस्ति। अथवा जनकत्वम् अत्र न घटते। पूर्वं यथा निरूपितं वस्तुतस्तु पक्षे प्रयोजकत्वमत्र जनकत्वं न, अपि तु यथाश्रुत प्रयोजकत्वमेव इत्येव। अनुकूलत्वमत्र प्रयोजकत्वं न तु जनकत्वपरम्। किमर्थं? निवर्तन प्रवर्तन
ज्ञानप्रवर्तनभ्रमादपि प्रवृत्तिर्दृश्यते। अनन्तरं प्रवर्तनज्ञानस्यापि कारणत्वं नास्ति भ्रमप्रमसाधारण्येन। तर्हि मध्ये तत्र स्वातन्त्र्येण अन्वयव्यतिरेको न क्लुप्तो इत्येवमुक्तं। तद्वदत्रापि निवृत्तिं प्रति जनकीभूतव्यापारः निवर्तना न भवति। किमर्थं? निवर्तनाभ्रमेणापि अनुमितिः कदा निवृत्तिर्भवितुमर्हति? कथमिति चेत् कदाचित् शिष्यः किञ्चित् कार्यं कुर्वन् आसीत्, क्रीडनं कुर्वन् आसीत्, नाम पठनकाले एवं किञ्चित् हस्तचालनादिकं कृत्वा पर्वस्फोटः, अङ्गुलीपर्वस्फोटः एवं यत् भवति तादृशपर्वस्फोटं वा कुर्वन् आसीत्। तत्काले गुरुभिः एवं दृष्टं, सः तथा यदा पर्वस्फोटं कृतवान् एवं रूपेण तत्काले गुरुभिः तद्दृष्टं, शब्दः सञ्जातः इति कृत्वा दृष्टं किञ्जातमिति। गुरवः मां दृष्टवन्तः इति कृत्वा सः किं चिन्तयति, मया एवं न कर्तव्यमिति गुरूणाम् अभिप्रायः स्यात्, गुरूणां निवर्तना स्यात् इत्येवं सः चिन्तयति। तादृश गुरूणां तथा किञ्चित् नास्ति मनसि। गुरवः एवमेव शब्दः आगतः, कुतः आगतः इत्येवं दृष्टवन्तः, तावदेव। परन्तु अयं चिन्तयति एवं न कर्तव्यम् इति गुरूणाम् इच्छा अस्ति इत्येवं निवर्तनाम् उन्नयति छात्रः। यस्मात् मया पर्वस्फोटः कृतः, पर्वस्फोटः पाठकाले न कर्तव्यः आसीत्, पठनकाले न कर्तव्यः आसीत् स्फोटः, परन्तु मया कृतः, तस्मात् गुरवः मां दृष्टवन्तः, तर्हि गुरूणाम् एवं न कर्तव्यमिति इच्छा अस्ति इत्येवं चिन्तयति। तर्हि अत्र निवर्तनाभ्रमः जातः। वस्तुतः आचार्याणां तथा निवर्तना नास्ति, तथापि निवर्तनायाः भ्रमः जातः। भ्रमवशात् सः तस्मात् कर्मणः निवर्तते, पर्वस्फोटादिसम्पादककर्मणः सः निवर्तते। तादृश क्रियायाः निवृत्तिर्भवति इत्येवम्। अतः निवृत्तिजनकत्वं निवर्तनायाः नास्ति, तज्ज्ञानस्य ज्ञायमानं सत्यम्। अस्तु, ज्ञानस्य उच्यतामिति चेत् मध्ये अनुमितिरायाति, अनिष्टसाधनत्वात् दिनुमितिरायाति। अतः स्वातन्त्र्येण अन्वयव्यतिरेको अत्रापि न क्लुप्तो इति। अतः जनकत्वघटितं यद् लक्षणमुक्तं तत् प्राचामताभिप्रायेण इति। प्राचामते इत्यस्य यदि स्वारस्यं वक्तव्यं, प्राचामते इत्यस्य अवतरणिका दीयमाना अस्ति। अतः निवर्तना नाम प्रवृत्त्यभावः इति स्वकीयसिद्धान्तः, तं मनसि निधाय प्राचामते एवम् इत्यादि लिखितम् इत्यादि किञ्चित् मास्तु। किमर्थं? निवर्तना अन्य, प्रवृत्त्यभावः अन्यः। प्रवृत्त्यभावः निवृत्तिः अनयोर्मध्ये अभेदः। निवर्तना तावत् निवृत्त्यपेक्षया भिन्ना एव इति। अयं स्वः सिद्धान्तः एव नास्ति, वस्तुतः तस्य सिद्धान्तः एव नास्ति इति। एवं रीत्या प्राचामते इत्यस्य सार्थक्यं वक्तुं न शक्यते, परन्तु मदुक्तरीत्या इदानीं भविष्यति। जनकत्वं न घटते इत्येवं, परन्तु जनकत्वघटितं यद् लिखितं तत् प्राचामताभिप्रायेण इत्येवं द्योतयितुं प्राचामते इति। भिन्नं, प्रवर्तनायाः भिन्नं बोध्यं, कस्मादपेक्षया भिन्नम् इति नोक्तम्। अतः प्रवर्तनरूपः यः धर्मः तदपेक्षया भिन्नः धर्मः अस्ति निवर्तना इत्येवम्। अत्र च आचाराधिकरणे वार्तिकन्यायसुधयोः ब्राह्मणत्वपुंस्तयोः अविवक्षा प्रदर्शनावसरे निषेधाधिकारेषु निवर्तनावाक्यार्थसिद्धये अनेके पक्षाः प्रदर्शिताः इत्येवम्। अनेके इति भवतु, अनेके पक्षाः प्रदर्शिताः। आचाराधिकरणं, तत्र आचाराधिकरणे आचारस्यापि स्मृतिमूलकतया वेदे नाम धर्मे प्रामाण्यं वक्तुं शक्यते इत्येवम् आचाराधिकरणम्। तादृश आचाराधिकरणे वसन्तोत्सवाद्याचाराणां विचारः यत्र क्रियते तदधिकरणम्। वार्तिकन्यायसुधयोः, वार्तिके न्यायसुधायाञ्च किम् उच्यते, तन्त्रवार्तिके एवञ्च तद्व्याख्याने न्यायसुधायां च वार्तिकन्यायसुधयोः नाम सप्तमी अस्ति। ब्राह्मणत्वपुंस्तयोः अविवक्षा प्रदर्शनावसरे, तत्र किं भवति, ब्राह्मणः सुरान् न पिबेत् इत्येवमस्ति। अहिच्छत्रब्राह्मणीनां सुरापानम् अस्ति, एवम् आचारः अस्ति। तर्हि यदि युष्माभिः आचारः प्रमाणमित्युच्यते, तर्हि अहिच्छत्रप्रदेशे ब्राह्मणीनां सुरापानं यद्वर्तते तदपि प्रमाणं स्यात्। यतोहि वेदे ब्राह्मणः न सुरां पिबेत् इत्युक्तं। ब्राह्मणः इत्यत्र पुंस्त्वमस्ति, पुमान् न पिबेत् इत्युक्तं, स्त्री न पिबेत् इति तु नोक्तम्। अतः ब्राह्मणी सुरां पातुं प्रभवति, आचारोऽपि वर्तते, निषेधोऽपि नास्ति इति जिज्ञासायां
ब्राह्मणत्व पुंस्तयोः अविवक्षा प्रदर्शनावसरे तत्र पुंस्त्वमपि न विवक्षितं ब्राह्मणत्वमपि न विवक्षितं सुरायाः सर्वांशे पानं न कर्तव्यम् इत्यभिप्रायः इत्येवं प्रदर्शनावसरे अयमंशस्तत्र साधनीयः अन्यथा लोके तावत् दुराचारोऽपि दृश्यते तादृशदुराचारानुरोधेन वेदानुमानं कर्तुं न शक्यते अतः तद्वारणीयम् अतः पुंस्त्वं तत्र अविवक्षितमित्युच्यते तर्हि ब्राह्मणीनामपि सुरापानं निषिद्धम् इति वक्तुं शक्यते अतः अविवक्षा प्रदर्शनीया तत्प्रदर्शनावसरे निषेधाधिकारेषु निवर्तनावाक्यार्थसिद्धये अनेके पक्षाः प्रदर्शिताः निषेधाधिकारेषु नाम तादृशनिषेधस्थले निवर्तनावाक्यार्थसिद्धये निवर्तनविषयकः यः वाक्यार्थः तदुपपादनीयः अस्ति तर्हि निवर्तना केन पदेन बुध्यते इत्येवम् अंशे अनेके पक्षास्तत्र प्रदर्शिताः तत्र प्रथमः पक्षः न ब्राह्मणं हन्यात् सत्यम् अत्र ब्राह्मणं न हन्यात् इत्यत्र भवतु ब्राह्मणः सुरां पिबेत् इत्यत्र पुंस्त्वमविवक्षितमिति वक्तुं शक्यते आचारसम्बन्धित्वेन न ब्राह्मणः सुरां पिबेत् इति परन्तु इदानीं ब्राह्मणं न हन्यात् इत्यस्मिन् स्थले ब्राह्मणत्वं पुंस्त्वम् इत्यादि अविवक्षितमित्येवं कस्यापि हननं न कर्तव्यं ब्राह्मणानां सुतरां न कर्तव्यम् इत्येवं ब्राह्मण्याः अपि हननं न कर्तव्यं यद्यपि ब्राह्मणम् इति पुंस्त्वमस्ति तथापि इत्यादौ केवलनयः अभाववाचकत्वेन केवललिङ्गः प्रवर्तनवाचकत्वेन च क्लुप्तस्य निवर्तनाबोधजनने सामर्थ्याभावात् क्लिप्तस्य पूर्वं क्लृप्तस्य इत्यासीत् इदानीं क्लृप्तस्य केवलनयः नय् यदि भूतले घटो नास्ति इत्यादिषु स्थलेषु नय् यद् वर्तते तस्य अभाववाचकत्वमस्ति निवर्तनावाचकत्वं नास्ति केवलः लिङ् अस्ति यजेत इत्यादिषु केवलमित्यनेन नय् असमभिव्याहृत लिङ् केवल नय् इत्यस्य लिङ् असमभिव्याहृत नय् इत्यर्थः नास्ति भूतले घटो नास्ति इत्यादिषु केवल नय् अस्ति नाम लिङ् असमभिव्याहृत नय् अस्ति तस्य अभाववाचकत्वं क्लुप्तं केवललिङ्गः नय् असमभिव्याहृतः यः लिङ् वर्तते प्रत्ययः तस्य प्रवर्तनावाचकत्वं क्लुप्तं क्लुप्तस्य निवर्तनाबोधजनने सामर्थ्याभावात् अतः नयः अभाववाचकत्वमस्ति केवलस्य लिङ्गः प्रवर्तनावाचकत्वमस्ति तर्हि निवर्तनाबोधजनने कस्य शक्तिः यत्र वर्तते कस्यापि सामर्थ्यं नास्ति किल इति जिज्ञासायां कस्यापि नास्ति सामर्थ्याभावात् अतः विनिगमनाविरहेण किं स्वीक्रियते पङ्कजपदे पङ्कजनिधात्वोः उभयोरपि शक्त्यन्तरकल्पनया पद्मत्वप्रकारकपद्मविशेष्यकबोधस्वीकारवत् इहापि नैलिङ्गोः उभयोरपि निवर्तनाबोधजनकत्वं शक्त्यन्तरकल्पनया स्वीक्रियते इत्येकः पक्षः उक्तः तत्र केवलस्य नयः अपि निवर्तनाबोधकत्वं नास्ति केवलस्य लिङ्गः अपि निवर्तनाबोधकत्वं नास्ति तर्हि निवर्तना केन बुध्यते नयि समभिव्याहृतस्थले लिङ्गात् बुध्यते तर्हि कथम् इति चेत् तत्र उक्तं पङ्कजादिदृष्टान्तेन पङ्कशब्दस्य अर्थः अन्यः ज इति जनिधातोः अर्थः अन्यः परन्तु पङ्कशब्दस्यापि पद्ममिति नार्थः ज इति धातोः जनिधातोः अपि पद्ममिति नार्थः प्रक्षालनाद्धिपङ्कस्य इति जनिधातु असमभिव्याहृतः केवलपङ्कशब्दः अस्ति तत्र पङ्क तादृश नाम एतत् असमीचीनजलादियुक्तं मृदेव तत्र अवगम्यते धूलिकादियुक्तं तादृशम् अवगम्यते यत्र केवलं घटः जायते इत्यादि केवल जनिधातुर्वर्तते नाम पङ्कपद असमभिव्याहृतः जनिधातुर्वर्तते तत्र उत्पत्तिः इत्याद्यर्थः दृष्टः अतः पङ्कशब्दस्यापि पद्मबोधकत्वं नास्ति जनिधातोः अपि पद्मबोधकत्वं नास्ति तथापि पङ्कज इति यदि मेलनं भवति तर्हि पङ्कजनिधात्वोः उभयोरपि शक्त्यन्तरकल्पनया यथा पद्मत्वप्रकारकपद्मविशेषकबोधः स्वीक्रियते नाम पद्मे रूढिरस्ति इति यथा स्वीक्रियते शक्त्यन्तरं यथा स्वीक्रियते तद्वदत्रापि केवलस्य नयः अभाववाचकत्वं भवतु
निवर्तनवाचकत्वं मास्तु, केवलस्य लिङ्गः प्रवर्तनवाचकत्वम् एव भवतु, निवर्तनवाचकत्वं मास्तु। तथापि यत्र नै लिङ् इत्येतदुभयं वर्तते, पङ्कज इत्येतदुभयं वर्तते, तर्हि यथा पद्मस्य बोधः पद्मे अतिरिक्ता च शक्तिः स्वीक्रियते, तद्वत् नैलिङ् इत्युभयोः समभिव्याहारः अस्ति, तर्हि उभयोः अपि पदयोः निवर्तनबोधजनकत्वं शक्त्यन्तरकल्पनया अस्माभिः स्वीकर्तुं शक्यते इत्येकः पक्षः निरूपितः। द्वयोः अपि शब्दयोः एका शक्तिर्भवतु इत्येव। यथा पङ्कजस्थले यथा एका शक्ति पदद्वयमस्ति, परन्तु एका रूढिः स्वीक्रियते, तद्वदत्रापि भवतु इति एकः पक्षः। शक्त्यन्तरकल्पनम् अत्र अस्ति। अथवा नयस्तात्पर्यग्राहकत्वम् अङ्गीकृत्य केवललिङ्गः एव निवर्तनवाचकत्वं स्वीक्रियते। एवं कदाचिदपि दृष्टम्। अत्र वृत्तिस्थले समभिव्याहतपदद्वयमस्ति चेत् कृदन्ततद्धितस्थले कदाचित् शक्त्यन्तरं स्वीक्रियेत। नाम सामान्यतः तत्रापि सर्वत्र न भवति, पाचकः इत्यादौ नास्ति, सामान्यतः पङ्कज इत्यादिषु स्थलेषु तत् वृत्तिः वर्तते, अतः द्वयोः पदयोः एका शक्तिः, यतोहि तत्र सुविभक्तिः एका एव भवति इति कृत्वा तत्र तथा स्वीकर्तुं शक्यते चेदपि नै इत्यत्रापि पृथक् सुबस्ति, लिङ् इत्यत्रापि सुब् नास्ति चेदपि तथा वृत्तिर्नास्ति, द्वयोः एका वृत्तिर्नास्ति। यत्र एका वृत्तिर्भवति तस्मिन् स्थले शक्त्यन्तरं कल्पयितुं शक्यते। पङ्कज इति एका वृत्तिरस्ति, पङ्कात् जायते इति पङ्कजः, तत्र एतदुच्यते किं सप्तम्याञ्जनेर्डः इत्येवं कृत् वृत्तिर्वर्तते, अतः कृदन्तवृत्तिरस्ति इति कृत्वा तत्र शक्तिः स्वीकर्तुं शक्यते। अनन्तरम् अन्यत्रापि एवं यत्र अन्यादृशमपि स्थलमेवं लभ्यते चेदपि तत्र यथा इदानीं समासस्थले अश्वकर्णः इत्येवम् उच्यते, अश्ववालः प्रस्तरः, अश्ववालशब्दस्य तत्र तृणविशेषे शक्तिः, अश्वकर्णशब्दस्य अपि अन्यत्र शक्तिरस्वीक्रियते, तृणसस्य विशेषे शक्तिः स्वीक्रियते। तत्र सर्वत्र समासवृत्तिरस्ति, अश्वस्य कर्णैव कर्णः इत्येवं किञ्चित्, अश्वस्य कर्णः इव कर्णः इत्येवं वा, अश्वस्य वालः इव वालः इत्येवं वा किञ्चित् तत्र समासः भवितुमर्हति। तथापि तृणविशेषे तत्र शक्तिः स्वीक्रियते, सस्य विशेषे च अश्वकर्णशब्दस्य शक्तिः स्वीक्रियते। नाम किम् अपेक्षते, वृत्तिः, न्यूनातिन्यूनं वृत्तिः अपेक्षते, काचन वृत्तिरस्ति चेत् तथा स्वीकर्तुं शक्यते। यदि वृत्तिर्नास्ति, द्वयोः पदयोः एका शक्तिरिति क्वचिदपि न दृष्टम्। वृत्तिघटकीभूतयोः द्वयोः भिन्नभिन्नार्थबोधकयोः एका शक्तिरिति स्वीकर्तुं शक्यते चेदपि तत्र अन्यस्मिन् स्थले यत्र वृत्तिर्नास्ति, भिन्नभिन्नार्थबोधकयोः शब्दयोः एका शक्तिरिति क्वचिदपि न दृष्टं वर्तते। तस्मादत्र नैलिङ् इत्येतयोः उभयोः अपि शक्त्यन्तरमिति वक्तुं न शक्यते। अतः अग्रिमः पक्षः उक्तः, नयस्तात्पर्यग्राहकत्वम् अङ्गीकृत्य द्वयोः शक्तिरिति मास्तु, नै तत्र तात्पर्यग्राहकः भवति, केवलात् लिङ्गः एव निवर्तनायाः बोधो भवति इति। अतः नै समभिव्याहारे तात्पर्यग्राहकत्वम् अङ्गीकृतमस्ति इति कृत्वा यजेतस्वर्गकामः इत्यादौ न भवति। अतः लिङ्गः एव प्रवर्तनायामपि शक्तिः, निवर्तनायामपि शक्तिः। पूर्वस्मिन् पक्षे गौरवमपि अस्ति, यतोहि लिङ्गः प्रवर्तनायामपि शक्तिः, नै समभिव्याहारस्थले निवर्तनायां शक्तिः इति। इदानीं तथा नाम नयः अपि शक्तिद्वयं, लिङ्गः अपि शक्तिद्वयम् इत्यपि गौरवम्। इदानीं तथा नास्ति, लिङ्गः शक्तिद्वयं, नयः तात्पर्यग्राहकत्वमेव इत्येवं। लाघवमप्यस्ति, यत् अत्यन्तम् अप्रसिद्धं, वृत्ति अघटिकीभूतयोः द्वयोः पदयोः मिलित्वा एकार्थबोधकत्वम् इत्यत्यन्तम् अप्रसिद्धं, सोऽपि इदानीं नास्ति। केवललिङ्गः एव निवर्तनवाचकत्वं स्वीक्रियते, एकस्यैव लिङ्गः शक्तिमत्वं, निवर्तनायां शक्तिः, लिङ् अस्ति चेदेव निवर्तना बुध्यते, अतः नयः तात्पर्यग्राहकत्वम् इत्येवं स्वीक्रियते इति द्वितीयः पक्षः। तृतीयः, अथवा नयः एव निवर्तनावाचकत्वं सामान्यतः विरोधप्रतीतिजनकत्वेन क्लुप्तस्य नयः एव विरोधिविशेषरूपनिवर्तनायां शक्तिकल्पनायाः उचितत्वात्। तृतीयः पक्षः उक्तः, लिङ्गः निवर्तनायां शक्तिर्मास्तु, नयः एव निवर्तनायां शक्तिर्भवतु। किमर्थम्? सामान्यतः नै अस्ति चेत् विरोधप्रतीतिजनकः भवति सः नै, विरोधप्रतीतिर्जायते। भूतले घटः नास्ति इत्युच्यते चेत् घटविरुद्धः अस्ति इत्येवं, घटविरुद्धः अभावः अस्ति इति। अभावप्रतीतिर्भवति, स च घटविरुद्धः अस्ति इत्येवं। घटः पटो न इत्युच्यते चेत् घटत्वपटत्वयोर्विरोधः अस्ति,
इत्यवगम्यते। घट पटो न पटभेदः घटे उच्यते इत्येवं तत्र घटत्वपटत्वयोः भेदः अवगम्यते नाम विरोधः अवगम्यते। अतः नै यदि वर्तते सामान्यतः विरोधप्रतीतिस्तु जायते। मृगो न भीमः कुचरो गिरिष्ठाः इत्यस्मिन् स्थले नै अस्ति तत्र सादृश्यमर्थः अतः सामान्यतः इत्युक्तम् उत्सर्गतः विरोधप्रतीतिस्तु जायते। अतः तादृशविरोधप्रतीतिजनकत्वेन क्लिप्तः यः नै तस्यैव विरोधिविशेषरूपनिवर्तनाबोधकत्वं वक्तुं शक्यते अस्ति। तत्र विरोधप्रतीतिजनकत्वम् अस्ति विरोधि विशेषरूपनिवर्तनायां शक्तिकल्पनम् उचितम् इत्येवम्। अतः लिङ्गः मास्तु इत्येवम् एकः पक्षः। तृतीयः पक्षः अयमेव पक्षः षष्ठाध्यायद्वितीयपादे पञ्चमेऽधिकरणे तन्त्ररत्ने पार्थसारथिमिश्रैः प्रदर्शितः। षष्ठाध्यायस्य द्वितीये पादे पञ्चमेऽधिकरणे तत्र तन्त्ररत्ने पार्थसारथिमिश्रैः अयं यः तृतीयः पक्षः सः उल्लिखितः अस्ति इत्येवम्। न्यायप्रकाशकारादयः नवीनाः अपि तमेव पक्षमाशिश्रीरे आश्रयं कृतवन्तः इत्येवम्। यः तादृश नयः एव निवर्तनानां शक्तिः लिङ् तत्र तात्पर्यग्राहकः इत्येवं पक्षः तैः अपि स्वीकृतः। चतुर्थः पक्षः अस्ति लिङ्गः तात्पर्यग्राहकत्वम् आश्रित्य एतादृशे विषये नयः निवर्तनावाचकत्वम् इत्येवम्। पूर्वापेक्षया किं वैलक्षण्यम् इति चेत् तत्र निवर्तना बुद्धि नयः एव निवर्तनवाचकत्वम् इति सामान्यतः उक्तं। तत्र लिङ् तात्पर्यग्राहकमिति नासीत्। यथा नयः अनेके अर्थाः भवन्ति तादृश अनेके अर्थाः अग्रे निरूप्यन्ते। तत्सादृश्यमभावश्च तदन्यत्वं तदल्पता अप्राशस्त्यं विरोधश्च नयर्थाः षट् प्रकीर्तिताः इत्येवं विरोधः प्रविष्टः तत्र ततः विरोधि निवर्तनामपि शक्तिः इत्येवं तत्र एकं लिङ्गः तात्पर्यग्राहकत्वम् इत्यादि किञ्चित् नास्ति। अतः तृतीयचतुर्थपक्षो वैलक्षण्यम्। तृतीये लिङ्गः तात्पर्यग्राहकत्वम् इति नास्ति। चतुर्थे तावत् लिङ्गः तात्पर्यग्राहकत्वम् आश्रित्य एतादृशविषये नयः निवर्तनवाचकत्वम् तत्रैव नयः निवर्तनवाचकत्वम् अन्यत्र न अन्यत्र शक्तिः अस्ति एव निवर्तनायाः बोधः लिङ्स्थले एव भवति इत्येवम् अभिप्रायः चतुर्थपक्षे। तृतीयचतुर्थयोः ईषदेव वैलक्षण्यं तद् अनुसन्धेयमस्ति तत्र इति एवं चत्वारः पक्षाः तत्र उल्लिखिताः आचाराधिकरणे वार्तिके न्यायसुधायां च। तत्र चतुर्थं पक्षम् उपक्षिपति शक्ततावच्छेदकञ्च शक्ततावच्छेदकञ्च तस्याः नैपदत्वम् इत्यस्ति तत्र उच्यते। अयं चतुर्थः पक्षः नैपदत्वम् अत्रैव उक्तं नयः निवर्तनवाचकत्वं लिङ् तात्पर्यग्राहकः इति चतुर्थः पक्षः अत्र उल्लिखितः अस्ति। तस्याः निवर्तनायाः तस्याः शक्ततावच्छेदकं तस्याः निवर्तनायाः शक्ततावच्छेदकं नैपदत्वम् इत्येवं तस्याः नाम निवर्तनायाः इत्यर्थः। ननु घटो नास्ति इत्यत्रापि तत्प्रतीत्यापत्तिः इत्यतः प्रवर्तनावाचकञ्च लिङ्गादिपदं तात्पर्यग्राहकम् इति तात्पर्यग्राहकम् इति न स्वीक्रियते। नै अस्ति चेत् यत्र नै अस्ति तत्र निवर्तनायाः बोधः स्यात्। घटो नास्ति इत्यत्रापि नै अस्ति तत्रापि निवर्तनायाः बोधः स्यादिति शङ्कायाम् उच्यते। प्रवर्तनावाचकं लिङ्गादिपदमेव तत्र तात्पर्यग्राहकमिति स्वीक्रियते। नास्ति इत्यस्मिन् स्थले लिङ् प्रयोगः न वर्तते तात्पर्यग्राहकं नास्ति इति कृत्वा निवर्तनाबोधः न स्वीक्रियते एवम्। अतः तात्पर्यग्राहकम् अपेक्षते एव। अन्यथा तात्पर्यग्राहकलिङ्गाद्यभावे बोधादिति अन्यथा नपचति चैत्र इत्यादौ नैपदात् अत्यन्ताभावस्य एव बोधः इत्येवम्। अन्यथा इतरथा एवं तत्र उभयथापि प्रयोगः अस्ति। अस्तु अयमर्थः नयः एव निवर्तनावाचकत्वम् अन्यथा लिङ्गः एव तद्वाचकत्वस्वीकारे नयः अर्थाभावेन शक्तत्वाभावात् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति पाणिनिसूत्रेण प्रातिपदिकसंज्ञायाः अभावात् सुपः अनुत्पत्त्या सुबन्तत्वनिबन्धनपदत्व अनापत्तेः अतः उक्तैव रीतिर्ज्यायसी इति। चतुर्थः पक्षः एव तत्र युज्यते इत्येवं समर्थनं क्रियते। किमर्थं नयः एव निवर्तनावाचकत्वं भवतु लिङ्गः तद्वाचकत्वम् यदि स्वीक्रियते दोषः आपाद्यते। नयः अर्थाभावेन यदि लिङ्गः एतद् निवर्तनाबोधकत्वम् यदि स्वीक्रियते तर्हि नयः कश्चन अर्थः एव न स्यात्। अर्थः एव नास्ति चेत्
शक्तत्वमपि न स्यात्। शक्तत्वं नास्ति चेत् अर्थवत्वं, यत् अर्थवान् यः शब्दः अधातुः प्रत्ययभिन्नः प्रत्ययान्तभिन्नः सः प्रातिपदिकसंज्ञकः भवतीति यदस्ति, तर्हि तेन अस्य अर्थवत्वमेव नास्ति इति कृत्वा प्रातिपदिकसंज्ञा एव न स्यात्। प्रातिपदिकसंज्ञाभावे तत्र सुपाम् उत्पत्तिरेव न स्यात्। अवीभावात् आप्सुपः इत्यादि निर्देशेन नयः अपि सुबुत्पत्तिरस्ति इति स्वीक्रियते। सुबुत्पत्तिर्नास्ति चेत् सुबन्तत्वनिबन्धनपदत्वमेव न स्यात् इत्येवं श्रमः अस्ति। अतः उक्ता एव रीतिर्जायसी, नयः एव निवर्तनवाचकत्वमिति भवतु इत्येवं सामान्यतः उक्तं तावदेव। मिगस्ति तद् उत्तरकाले अपरः अपि तत्र पक्षः अस्ति। अग्रिमः पक्षः निवर्तनायाः वाचकपदविचारः। लिङ्गावा निवर्तनोच्यते, नैपदन्तो प्रवृत्त्यभाव अनुवादकं सत् तात्पर्यग्राहकम् इत्यादि प्राचीनमतं कौस्तुभे एव व्यक्तम् इति। पूर्वं तावत् ग्रन्थे नयः निवर्तना अर्थः शक्यार्थः तात्पर्यग्राहकं लिङ् पदं भवति इत्येवम् उक्तम्। इदानीं विपरीतमुच्यते। किमिति? लिङ्गः निवर्तनबोधकत्वं भवतु, लिङ्गा वा निवर्तनोच्यते, लिङ्गः एव निवर्तनबोधकत्वं न वाचकत्वं भवतु, नैपदं तावत् तात्पर्यग्राहकं भवति इति पूर्वापेक्ष्य विलक्षणत्वेन अत्र उक्तम्। किमर्थम् अयं पक्षः इदानीम् अत्र निरूपितः? यतोहि पूर्वमेव अत्र अयमर्थः इत्यादिना चतुर्थः पक्षः ईषत् समर्थितः। नयः लिङ्गः निवर्तनवाचकत्वे दोषः आपादितः, नयः एव निवर्तन, अन्यथा लिङ्गः तद्वाचकत्वं नयः अर्थवत्वाभावेन प्रातिपदिकसंज्ञा न स्यात्, तदभावे सुबुत्पत्तिर्न स्यात्, तदभावे पदत्वमपि न स्यात् इत्येवम् आपादनमुक्तम्। किञ्च पूर्वमपि विरोधप्रतीतिजनकत्वेन क्लिप्तस्य विरोधिविशेषरूपनिवर्तनाय शक्तिर्वक्तुं शक्यते इत्येवं सर्वमुक्तम्। तर्हि एवं सर्वं स्वारस्यं कस्मिन् पक्षे वर्तते? नयः निवर्तनवाचकत्वपक्षे अस्ति। इदानीं पुनः लिङ्गः निवर्तन इत्येवं किमर्थं ग्रन्थकारः द्वितीयस्थाने आनयति इति चेत् एवं तत्र स्वारस्यमस्ति। विधिः तादृशीया निवर्तन अस्माभिः स्वीक्रियते, शब्दवृत्तिधर्मः सः लिङ्गादिशब्देषु कल्प्यते इत्येवम् अस्माभिः उच्यते। लिङ्गादिशब्देषु शब्दवृत्ति अलौकिकः धर्मः यः अस्माभिः शाब्दभावना इत्याद्युच्यते, प्रेरणा प्रवर्तना इत्यादि यद् उच्यते अलौकिकः धर्मः, तादृशी निवर्तनापि काचन वक्तव्या। तद् नै शब्दस्थले स्वीक्रियते चेत् अननुगमः भवति। तर्हि क्व निवर्तनाया शक्ति? अलौकिकः धर्मः क्व स्वीक्रियते? प्रवर्तना वा भवतु निवर्तना वा भवतु अलौकिकः धर्मः लिङ्गादिशब्देष्वेव स्वीक्रियते इति वक्तुं शक्यते। अतः निवर्तनायाः एव वक्तव्यं। नैपदस्थले स्वीक्रियते चेत् अननुगमः। प्रवर्तनारूप अलौकिकधर्मस्य आश्रयः लिङ् शब्दः, निवर्तनारूप अलौकिकधर्मस्य आश्रयः नै शब्दः इत्येवम् अननुगमः स्यात् इत्येकम् इति पूर्वस्मिन् पक्षे स्वारस्यमस्ति। इतोपि पूर्वस्मिन् पक्षे तत्र लिङ् तात्पर्यग्राहकं भवति इत्युक्तं सत्यम्। नयः एव निवर्तनवाचकत्वं, लिङ् तात्पर्यग्राहकम्। अस्तु, लिङ् शब्देन कश्चन अर्थः बुध्यते वा? न बुध्यते। अत्यन्तम् अनर्थकं स्यात् लिङ् शब्दः। न आख्यातमस्ति, आख्यातलिङ् इत्यनयोः भेदः मया प्रदर्शयितुं न शक्यते, ज्ञायते। आख्यातेन कृतिर्बुध्यते, संख्यापि बुध्यते, सर्वं ज्ञायते चेदपि लिङ् त्वावच्छिन्न शक्तता निरूपित शक्यताश्रयः कश्चन तत्र अस्ति वा? पूर्वोक्तपक्षे नास्ति, कश्चिदपि नास्ति। यतोहि निवर्तन केन बुध्यते? नै शब्देनैव बुध्यते। तर्हि लिङ् शब्दः कीदृग्रूपेण तात्पर्यग्राहकः जातः? अत्यन्तं स्वार्थ उपस्थापनं विनैव स्वस्य अर्थः शाब्दबोधे नैव भासते, तादृग्रूपेण सः तात्पर्यग्राहकः जातः। तस्मिन् वाक्ये सः अत्यन्तं निरर्थकः जातः, तस्य अर्थः कश्चन शाब्दबोधे नैव भासते इत्येवम् आपत्तिरस्ति। अस्मिन् तु स्थले तथा नास्ति, वैलक्षण्यमस्ति। किम् इति चेत्
नै शब्दः प्रवृत्त्यभाव अनुवादकं सत् नयः कश्चन अर्थः अस्ति। नयः अभावः अर्थः अस्ति। स च अभावः प्रतियोगितासम्बन्धेन कृतो वन्वेति। अयम् अंशः अस्माभिः पूर्वं दृष्टः। यत्र नैयायिकमते सप्तकार्यकरणभावाः आपादिताः, तदुत्तरकाले अस्मन्मते चत्वारः एव कार्यकरणभावः इति नै समभिव्याहारे तदभावः प्रतियोगितासम्बन्धेन कृतो वन्वेति इति पूर्वं निरूपितम्। तर्हि नयः अत्र अभावः अर्थः अस्ति, स च अभावः प्रवृत्तो वन्वेति। यद्यपि अयं प्रवृत्त्यभावः प्रमाणान्तरेण अस्माभिः ज्ञातुं शक्यते, निवर्तन अस्ति चेदपि अनुवादकं स च बुध्यते। नयः कश्चन अर्थः अस्ति, अभावः, स च शाब्दबोधे भासते। अतः शाब्दबोधे भासमानः अर्थः कश्चन अस्ति इति कृत्वा नै शब्दः सार्थकः। सार्थकः सन् तात्पर्यग्राहकः अस्ति नै शब्दः। तदत्र स्पष्टतया लिखितं। प्रवृत्त्यभाव अनुवादकं सत् तात्पर्यग्राहकमित्येन। अनेन अयं पूर्वस्मिन् अंशे एव अस्वारस्य द्योत्यते। पूर्वं तावत् लिङ् शब्दः अत्यन्तं निरर्थकः आसीत्। निरर्थकः सन् तात्पर्यग्राहकः। यथा प्राप्तोदको ग्रामः, आरूढवानरः वृक्षः इत्यादिषु स्थलेषु आरूढवानरः अथवा प्राप्तोदकः इत्यस्मिन् स्थले प्राप्तशब्दस्य अर्थः कश्चन नैव स्वीक्रियते नैयायिकैः। उदकशब्देनैव सर्वोऽप्यंशः अत्र स्वीकर्तव्यो भवति। सर्वोऽप्यंशः इत्यस्य कः अर्थः इति चेत् तादृश उदकसम्बन्धी प्राप्तिकर्म इत्यर्थः। उदकसम्बन्धी प्राप्तिकर्म इति उदकशब्दस्य लक्षणं। प्राप्तोदको ग्रामः इत्येवम् अस्मिन् स्थले तत्र प्राप्तिः अस्ति इति कृत्वा तादृश उदककर्मकप्राप्तिकर्म इत्यपि तादृश ग्रामः इत्येवं वक्तुं शक्यते। आरूढवानरः इत्यस्मिन् स्थलेपि वानर आरोहण अधिकरणम्। आरूढः वानरः यस्मिन् वृक्षे, सः वृक्षः आरूढवानरः इत्येवम्। अतः वानर आरोहण, वानरकर्तृकं यद् आरोहणं तादृश आरोहणस्य अधिकरणम् इत्येवम् अर्थः तत्र स्वीकार्यः भवति। तर्हि तत्र आरूढशब्दः स्वार्थं नैव उपस्थापयति। नाम आरोहणमित्यर्थस्तु लभ्यते, प्राप्त वानरशब्देन सह अर्थः लभ्यते, आरोहणशब्देन न लभ्यते। अतः तत्र तादृशस्थले बहुव्रीहिस्थले सामान्यतः प्रथम यद्वर्तते, प्रथमं यत् पदमस्ति तत् तेन बुध्यमानः अर्थः तत्पद उपस्थाप्यत्वेन शाब्दबोधे नैव भवति। नाम पदान् सः अर्थस्तु भासते, परन्तु तत्पदं तदर्थ उपस्थापकमिति नास्ति। तत्र सर्वांशे निरर्थकः सन् प्रथमः शब्दः, समासघटकीभूतः प्रथमः शब्दः किं भवति, तात्पर्यग्राहकः भवति इत्येवम्। एवञ्च गभीरायां नद्यां घोषः इत्येवम् उच्यते। तत्र गभीर नद्यां घोषः इत्येवं नदीतीरे लक्षणां स्वीकृत्य अन्वयः वक्तव्यः। गभीर इत्यत्र तावत् गभीरस्य नदीशब्दस्य नदीतीरे लक्षणा वक्तव्या भवति। परन्तु नदी तीरमिति यदि उच्यते तर्हि नदी इति पदार्थ एकदेशो जातः। नदीतीरं लक्ष्यते चेत् नदी इत्येकदेशः जातः। उपरि विशेषणं राजपुरुषे इत्यत्र राजा इति यथा विशेषणं भवति तत्तु नदीतीरं लक्ष्यते चेत् नदी इति विशेषणं भवति इति। विशेषणे इतरस्य अन्वयः न भवति, रुद्धस्य राजपुरुष इति न भवति, एकदेशान्वयः न स्वीक्रियते। अतः गभीरस्य गभीरत्वस्य नद्याम् अन्वयः वक्तुं न शक्यते। अतः गभीरपदं सर्वांशे तात्पर्यग्राहकं, तदुपस्थापितः अर्थः शाब्दबोधे नैव भासते। परन्तु गभीररूप अर्थः भासते, सः केन उपस्थापितः, नदीपदेनैव उपस्थापितः। नदीशब्दस्यैव गभीरनदीतीरे लक्षणा स्वीक्रियते इत्येवं। क्वचित् तात्पर्यग्राहकः कीदृशः भवति, स्वार्थं नैव उपस्थापयति, स्वार्थम् अनुपस्थापयदेव किं भवति, तात्पर्यग्राहकं भवति इति। तादृशं गभीराय नद्यां घोष इत्यत्र गभीरशब्दो वा स्यात्, प्राप्तोदको ग्रामः इति वा प्राप्तशब्दो वा स्यात्, तादृश प्राप्तपदजन्य
तादृश अर्थोपस्थितिजन्यशाब्दबोधः कश्चन नास्ति। प्राप्तरूपस्य अर्थस्य भानमस्ति, प्राप्तपदस्य अर्थः तस्य भानं तु भवति, परन्तु तद् भानं प्राप्तपदजन्यं नास्ति इत्येवं तद् मम तथा अपेक्षा अस्ति। तस्य सर्वांशे तस्य निरर्थकत्वं, तद्वत् निरर्थकत्वं कस्य अस्ति? प्राक् पक्षे लिङ्गः अस्ति। लिङ्गवशा निवर्तना बुध्यते सत्यं, परन्तु लिङ् शब्दस्य कश्चन अर्थः अस्ति वा तत्काले? नैव अस्ति। नयः एव किं स्वीक्रियते? निवर्तनावाचकत्वं स्वीकृतमस्ति इति कृत्वा गभीरायां नद्याम् इत्यत्र यथा निरर्थकत्वापन्नं निरर्थकं सत् तात्पर्यग्राहकं तज्जातं, तद्वदत्रापि लिङ् शब्दः निरर्थकः सन् तात्पर्यग्राहकः सञ्जातः पूर्वस्मिन् पक्षे। अत्र तु तथा नास्ति। प्रवृत्त्यभाव अनुवादकं सत् तात्पर्यग्राहकम्। सशङ्खचक्र हरिः पूज्यः इत्यस्मिन् स्थले सशङ्खचक्रः इति तात्पर्यग्राहकः शब्दः अस्ति। तद्वशात् हरिशब्द नानार्थक हरिशब्दस्य विष्णुरूपः अर्थः ग्राह्य इत्यंशः स्वीक्रियते। तत्र यथा सशङ्खचक्रः शब्दः स्वार्थमुपस्थापयन् तात्पर्यग्राहकः भवति, तादृश सशङ्खचक्र शब्दजन्य पदार्थोपस्थितिः शाब्दबोधं प्रति कारणमस्ति तत्र। अत तात्पर्यग्राहकत्वमप्यस्ति। तद्वत् अत्र नैपदजन्योपस्थितिः शाब्दबोधं प्रति कारणमस्ति। यतोहि प्रवृत्ति अभावः बुध्यते किल, अभावविषयकः स च अभावः नैपदेनैव बुद्धः अस्ति। अभावेन बुध्यमानः नैशब्देन जायमानः यः अभावग्रहः अभावरूपपदार्थोपस्थितिः तादृश उपस्थितिजन्य शाब्दबोधः अस्ति इति कृत्वा नैशब्दस्य सार्थक्यम् अस्ति अस्मिन् पक्षे। तात्पर्यग्राहकमपि स्वीक्रियते। अतः पूर्वपक्षापेक्ष वैलक्षण्यमस्ति। पूर्वं लिङ्गः अत्यन्तं वैयर्थ्यमस्ति, तद्वदत्र नास्ति। अत एव यद्दूषणमुक्तं प्रातिपदिकत्वं न स्यात्, तेन सुबुत्पत्तिर्न स्यात्, तेन पदत्वमपि न स्यात्, तद्गतम्। नैशब्दः इदानीम् अभावबोधकः अस्ति, अभावबोधकः अस्ति इति कृत्वा अर्थवत्वम् आगतम्, अर्थवत्वमस्ति इति कृत्वा सुबुत्पत्तिरस्ति, सुबुत्पत्तिरस्ति इति कृत्वा पदत्वमप्यस्ति एव, अतः सोऽपि दोषो नास्ति इत्येवं सम्यगस्ति इति इत्यपि अत्र वैलक्षण्यं चिन्तयितुं शक्यते। पूर्वोक्तदोषो नास्ति। इतोपि तत्र वैलक्षण्यमेवमस्ति, नया प्राक् पक्षे निवर्तनायां शक्तिः स्वीक्रियते चेत् अभावोऽपि वक्तव्यः अस्ति। यतोहि प्रवृत्त्यभावः वक्तव्यः अस्ति। निवर्तनाय केन सम्बन्धेन अन्वयः? स्वविषयकज्ञानविशेषजन्य अनुमितिप्रयुक्त अभावप्रतियोगित्वमिति अयमभावः कथं लब्धः इत्येवम्। अतः अभावोऽपि वक्तव्यः, निवर्तनापि वक्तव्या इति शक्यार्थद्वयोः शक्यार्थयोर्भानं स्यात्। एकस्मात् पदात् द्वयोः शक्यार्थयोः भानं व्युत्पत्तिमन्तरेण न भवति। यथा तत्र सूर्याचन्द्रमसोः भानं भवति। पुष्पवन्तशब्दात् सूर्याचन्द्रमसोः पृथक् शक्त्या, सूर्ये च अन्या शक्तिः, अत्र च अन्या शक्तिः, पृथक् पृथक् शक्तिरस्ति चेदपि व्युत्पत्तिवैचित्र्याद् युगपद्बोधः स्वीक्रियते इति। तत्र पृथक् शक्तिरित्यत्र मतभेदः अस्ति। एकयोक्त्या दिवाकरनिशाकरो इति, एकयोक्तिर्नाम एका एव शक्तिरिति इत्यादि व्याख्याने पूर्वम् अस्माभिर्दृष्टं, तावतापि सामान्यतः उक्तम् इति। अतः इति भिन्ना भिन्ना शक्तिरस्ति चेदपि युगपद्बोधः तत्र लिङ् शब्दस्थले नैयायिकैर्यथा उच्यते, लिङ् शब्दस्य इष्टसाधनत्वे कृतिसाध्यत्वे च भिन्ना भिन्ना शक्तिरस्ति, परन्तु सर्वे अर्थाः तत्र प्रतीयन्ते इत्येवम्। अतः तत्र व्युत्पत्त्यन्तरं कल्पनीयं भवति इति यथा नैयायिकैरुच्यते पूर्वमागतमयंश, तद्वदत्र पूर्वस्मिन् पक्षे व्युत्पत्त्यन्तरं कल्पनीयम्। यतोहि नयः यः शक्यार्थः अभावः सोऽपि बुध्यते, यः शक्यार्थः निवर्तनारूपः अर्थः सोऽपि बुध्यते, अतः उभयोर्बोधः अङ्गीकार्यः। अतः व्युत्पत्त्यन्तरकल्पनमपि पूर्वस्मिन् पक्षे अस्ति। अस्मिन् पक्षे तु तथा नास्ति। नै प्रवृत्त्यभावमेव बोधयति, निवर्तनान् न बोधयति। निवर्तनात् तु लिङ्गा बुध्यते, लिङ्ग अन्यः अर्थः कश्चन न बुध्यते। अतः एकस्यैव पदस्य शक्यार्थद्वयोपस्थापनमित्यादि व्युत्पत्त्यन्तरकल्पनादिप्रसक्तिः पूर्वस्मिन् पक्षे नास्ति इत्येवम्। यत्तु अन्यद्दूषणमुक्तमासीत् किमिति, विरोधबोधकत्वेन क्लिप्तः नैवर्तते, तर्हि तत्र विरोधविशेषरूपबोधकत्वं स्यादिति। तथा सति लक्षणः स्यात्। किमर्थं? विरोधबोधने शक्तिरस्ति, तर्हि इदानीं विरोधी बोधनीय अस्ति। निवर्तना नाम विरोधो न, निवर्तना नाम विरोधिनी इति वक्तव्यम्। तर्हि विरोधबोधने शक्तिरस्ति चेत् विरोधिबोधनं
लक्षणयापि उपपद्यते तर्हि शक्तिः किमर्थम्? गङ्गाशब्देन गङ्गासंयुक्तस्य तीरस्य लक्षणयापि बोधोपपत्तौ संयोगादिलक्षणयापि बोधोपपत्तौ पुनः तीरेऽपि शक्तिः स्वीक्रियते वा? न स्वीक्रियते। तद्वदत्रापि तादृशविरोधवाचकत्वं यदि नयः अस्ति, विरोधप्रतीतिजनकत्वं विरोधवाचकत्वं यद्यस्ति तर्हि विरोधिप्रतीतिः लक्षणेऽप्युपपद्यते इति कृत्वा शक्तिरेव न सिद्ध्येत् इत्येवमपि आपत्तिः। अतः इदं भवतां मते उपोद्बलकं न अपि तु बाधकमेव अस्ति इत्येवम्। अतः तत्र यद् दूषणद्वयमुक्तं तद् दूषणं वस्तुतः नास्त्येव। अस्मिन् पक्षे दूषणद्वयमुक्तं नाम तत् इत्यादि तन्नास्ति। एवञ्च अत्रैव स्वारस्यमस्ति। अतः नैपदन्तु प्रवृत्त्यभाव अनुवादकं सत् तात्पर्यग्राहकम् इत्यादि प्राचीनमतं कौस्तुभेव व्यक्तम्। एवम् अनेकानि यानि मतानि वर्तन्ते तानि कौस्तुभेव द्रष्टव्यानि इत्येवम्। तर्हि आहत्य नयः वाचकत्वमिति पक्षमुक्त्वा लिङ्गस्तात्पर्यग्राहकत्वमिति प्रथमः पक्षः उक्तः। लिङ्गः निवर्तनवाचकत्वं वाचकत्वं नैपदन्तु तात्पर्यग्राहकमिति पक्षः किमर्थं द्वितीयस्थाने आनीतः इति चेत् तद् अस्माभिः युक्तिद्वयं चिन्तितं। का युक्तिरिति चेत् पूर्वं शब्दवृत्तिधर्मः अलौकिकः धर्मः कदाचित् लिङि कल्पनीयः कदाचित् नै शब्दस्थले कल्पनीयः इति अननुगमः। स च अननुगमः इदानीं नास्ति, सर्वत्र लिङि एव भवति इत्येकं। द्वितीयं तावत् नै शब्दस्य अस्मिन् पक्षे तात्पर्यग्राहकत्वं सार्थकस्य तात्पर्यग्राहकत्वम् अङ्गीक्रियते इत्येवं। पूर्वस्मिन् पक्षे निरर्थकस्य तात्पर्यग्राहकत्वम् इत्येवम् आपत्तिः इति द्वितीयम् इत्येवं। निरर्थकस्य नाम लिङ् शब्दः कञ्चन अर्थमेव नोपस्थापयति चेदपि तत् तात्पर्यग्राहकं। प्राप्तोदको ग्रामः इत्यादिषु प्राप्तशब्दः यथा गभीराय नद्याम् इत्यत्र गभीरशब्दः यथा निरर्थकः सन् तात्पर्यग्राहकः शब्दः भवति तद्वदयमापद्येत। परन्तु अत्र अस्मिन् पक्षे तथा नास्ति। नै शब्दस्य सार्थकं सत् तात्पर्यग्राहकम् अस्ति नैपदं। तदेव वक्तुं प्रवृत्त्यभावानुवादकं सत् तात्पर्यग्राहकम् इत्येवम् इति। यद्दूषणमुक्तं नयः पदत्वस्य अभावरूपार्थः स्वीकृतः एव, अतः सुबुत्पत्त्या पदत्वं वक्तुं शक्यते। यदपि नयः विरोधिवाचकत्वं प्रसिद्धम्, अतः विरोधिरूपार्थे शक्तिः इति तदपि न। विरोधवाचकत्वमस्ति तर्हि विरोधी लक्षणेऽपि बोद्धुं शक्यते, पुनः विरोधिनी अपि शक्तिः किमर्थम् इत्येवम् आपद्यते। अतः तथा स्वारस्यं पूर्वस्मिन् पक्षे नास्ति। सम्यक् उपपत्तिस्तु अनेनैव पक्षेण भवति इति कृत्वा किञ्च तत्र नय पूर्वस्मिन् पक्षे नै इति शब्देन द्वयोः अभावस्यापि बोधः निवर्तनयाः अपि बोधः इति व्युत्पत्तिवैचित्र्यं प्रकल्पनीयं। तद् तत्र नास्ति। यद्यपि ते संसर्गविधया भासन्ते इति वदेयुः, परन्तु भानं वक्तुं शक्यते चेत् पदमस्ति, भानं वक्तुं शक्यते चेत् किमर्थं संसर्गादि। अतः तथा व्युत्पत्तिवैचित्र्यादिकं प्रकल्पितैः निरूपणीयम्। अत्र तथा किञ्चित् नास्ति इति कृत्वा अयमेव पक्षश्रेयान् पूर्वपक्षापेक्षया अयं पक्षश्रेयान् इत्येवं यावन्ति तत्र मतानि तानि कौस्तुभे द्रष्टव्यानि इत्येवम् अंशः तत्र निरूपितः अस्ति। इतः ऊर्ध्वं व्याख्यानादिकमस्ति। तदग्रिमकक्षायां पश्यामः। नमस्कारः।